ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ नमो नारायणाय। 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 ॐ ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम, सुप्रभातम। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। We will chant the yesterday's portion and proceed further as always. सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणीश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः
अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः. Please repeat. Remember, second and third time you please repeat. भूतावासो वासुदेवः भूतावासो वासुदेवः भूतावासो वासुदेवः सर्वासुनिलयो नलः सर्वासुनिलयो नलः सर्वासुनिलयो नलः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दर्पः दर्पदो दृप्तो दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः दुर्धरोऽथा पराजितः दुर्धरोऽथा पराजितः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः. It is very important that we chant, first of all, learn slowly, properly, correctly, and even later, especially when we are chanting in a group, with a big group when we are chanting, it would be nice to chant slowly because of two reasons. The proper speed should be maintained, and why slowly is only to avoid mistakes. One. Of course, there is one more very important reason which we may kindly consider, that elderly people cannot chant very fast. Unlike some of the other chantings,
This requires lot of breath control. So elderly generation will have a little issue in holding on to the breath. So little slower chanting will help them also to be with the crowd. Alright, it is a matter of courtesy also towards the elders. Therefore, please practice chanting slowly. Practicing chanting slowly is very important because abhyasa, that practice alone, your mind will follow. Therefore, practice slowly. That habit of chanting slowly should definitely come to all. And Bhagavan also will be happy to listen to it slowly. Slowly doesn't mean that you have to drag every word. That is not what I meant. But every word must be clear. Therefore, please practice slowly. I keep this telling time and again. Because once you learn, then it is very difficult to hold the mind to practice slowly. It is like, riding a bike or a cycle also. Initially, rules and regulations we follow to learn it properly. But once you learn it well, then we go in such a speed as though we know everything. Accidents happen only to the one who has learned the vehicle properly. For learners, accidents doesn't happen. Therefore, please practice slowly. Bhutavaso Vasudevas Sarvasu Nilayo Nalaha Darpaha Darpado Dripto Durdharotha Parajitaha Vishvamurtir Mahamurtihi Vishvamurtir Mahamurtihi Vishvamurtir Mahamurtihi Deeptamurtiramurtiman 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 Vishvamurtir Mahamurtir Deeptamurtiramurtiman Anekamurtiravyaktaha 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 Shatamurtishatananaha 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 Anekamurtiravyaktashatamurtishatananaha Vishvamurtir Mahamurtir Deeptamurtiramurtiman Anekamurtiravyaktashatamurtishatananaha. Remember here, eko, not yeko. Alright? Eko naikasavah Kim Eko naikasavah Kim Eko naikasavah Kim Yattat padamanuttamam Yattat padamanuttamam Yattat padamanuttamam Eko naikasavah Kim Yattat padamanuttamam Lokabandhur Lokanatho Lokabandhur Lokanatho
लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः माधवो भक्तवत्सलः माधवो भक्तवत्सलः एको नैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो सुवर्णवर्णो हेमाङ्गो सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी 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 सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो वीरः विषमशून्यो वीरः विषमशून्यो घृताशीरचलश्चलः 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 सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो अमानीमानदो मान्यो अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् धृक् that k has to be clearly pronounced लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सुमेधामेधजो धन्यः सुमेधामेधजो धन्यः सत्यमेधाधराधरः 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 सुमेधामेधजो धन्यः सत्यमेधाधराधरः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः तेजो वृषोद्युतिधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः सर्वशस्त्रभृतांवरः सर्वशस्त्रभृतांवरः
तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो प्रग्रहो निग्रहो व्यग्रो प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः नैकशृङ्गो गदाग्रजः नैकशृङ्गो गदाग्रजः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः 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 चतुर्व्यूहश्चतुर्गतिः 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 चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुरात्मा चतुर्भावः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् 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 चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा समावर्तो निवृत्तात्मा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्लभो दुर्गमो दुर्गो दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा दुरावासो दुरारिहा दुरावासो दुरारिहा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः शुभांगो लोकसारंगः
शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः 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 शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा इंद्रकर्मा महाकर्मा इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः कृतकर्मा कृतागमः कृतकर्मा कृतागमः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो. Here you have to be a little careful. Earlier also there was one Udbhavaha. There we said Udbhavaha Kshobhano. There because of Ksha. Here it is only Sa. So here Udbhavaha should not come. And in case with less concentration, if you say Udbhavaha, then because of your own practice, you will start chanting Udbhavaha Kshobhano and then continue. This loop will continue. Why? Because we are not attentive. So here it is Udbhava Sundaraha. All right. Udbhava Sundara Sundo. Udbhava Sundara Sundo. Udbhava Sundara Sundo. Ratnanabha Sulochanah. Ratnanabha Sulochanah. Ratnanabha Sulochanah. Udbhava Sundara Sundo. Ratnanabha Sulochanah. Arko Vajasana Shringi. Arko Vajasana Shringi. Arko Vajasana Shringi. Jayantas Sarva Vijjayi. Jayantas Sarva Vijjayi. Jayantas Sarva Vijjayi. Arko Vajasana Shringi. Jayantas Sarva Vijjayi. Udbhava Sundara Sundo. Ratnanabha Sulochanah. Arko Vajasana Shringi. Jayantas Sarva Vijjayi. Suvarna Bindurakshobyah. Suvarna Bindurakshobyah. Suvarna Bindurakshobyah. Sarvavagishwareshwarah. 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 Suvarna Bindurakshobhyah. Sarvavagishwareshwarah. Mahahrado. Remember, it is Hra. It is not Hr or it is not Hri. Alright. Mahahrado Mahagarto. Mahahrado Mahagarto. Mahahrado Mahagarto.
महाभूतो महानिधिः महाभूतो महानिधिः महाभूतो महानिधिः महाह्रदो महागर्तो महाभूतो महानिधिः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः कुमुदः कुन्दरः कुन्दः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः पर्जन्यः पावनोऽनिलः पर्जन्यः पावनोऽनिलः. Earlier the word was analaha. Here it is anilaha. Therefore, a little concentration is required. Parjanyah pavanoऽnilaha kumudah kundarah kundah parjanyah pavanoऽnilaha amritamshomrtavapuhu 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 सर्वज्ञः सर्वतोमुखः सर्वज्ञः सर्वतोमुखः सर्वज्ञः सर्वतोमुखः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः. It should not become suvrita. It is suvrata. सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः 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 सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोद्धोदुम्बरोऽश्वत्थः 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 चाणूरान्ध्रनिषूदनः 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 न्यग्रोद्धोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोद्धोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः
सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो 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 भयकृद्भयनाशनः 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 अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो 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 गुणभृन्निर्गुणो महान् गुणभृन्निर्गुणो महान् गुणभृन्निर्गुणो महान् अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः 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 प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः. Here in some of the books, Vamshavardhanaha, D plus Dha is there. In some other books, that small Alpa Prana D is not there, only Vardhanaha is there. Both seems to be accepted, because especially even in Gita Press book itself, in two different books, these two versions are there. Therefore, whichever you have in your book, follow that book. Both are acceptable. Adhritasvadhritasvasyah pragvamsho vamshavardhanaha anurbrihat krishasthulo gunabhrinnirguno mahan adhritasvadhritasvasyah pragvamsho vamshavardhanaha. Now we will chant the 15 shlokas. भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः
व्यक्तः शतमूर्तिः शताननः एको नैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्जयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः. Today's homework. I hope you have done yesterday's homework. Today's homework. From today is 26th. We have 5 days. Each day, this is only a request. It is not a command or an order. We cannot do that. Request is, please call over the phone minimum 5 people. If you are very enthusiastic, you can add a few more numbers. But minimum 5 people you have to call. And don't call people whom you know very well that they will chant. Call people who may not be aware. Alright? And tell them this is a beautiful program. Please join us. And those people who are not in your WhatsApp list or something like that, those people you call, so that they are also added up in the Samashti Sankalpa. This is your homework from today for the next 5 days up to 30th. From 1st, don't worry about the world. Don't worry about whether people will chant or not.
Karmanyevadhikaraste ma phaleshu kadachana. Gita says, my duty is to inform, to chant is their choice. That is exactly what I am doing now. Alright. Therefore, call 5 people minimum, maximum. Relatives, neighbors, friends, colleagues, anybody. Alright. You can also do one thing. You can choose minimum 5, I said, one colleague, one relative, one friend, one neighbor, one enemy. I know you won't. But like that. If you can, if you are courteous enough, if you are liberal enough, if you are wonderful, you may add one more. 2 colleagues, 2 neighbors, 2 friends, like that. Yena kena prakarena mana krishne niveshayet, it is said. So we will do our job. Alright. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om.